कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। श्रीगुरुभ्यो नमः। हरिः ॐ। रश्यावाश्वेति सप्तदशस्य सूक्तस्य आत्रेयस्यावाश्वो मरुतो अनुष्टुभे षोष्टी षोडशी सप्तदश पन्थ्यः। ॐ रश्यावाश्वधृष्णुयार्चा मरुद्भिर्ऋक्वाभिः ये अद्रोधमानुष्वधं श्रवो मदन्ति यज्ञियाः ते हि स्थिरस्य शवासः सखायः सन्ति धृष्णुया ते यामन्नाधृषद्विनस्मना पान्ति शश्वतः ते स्पन्द्रासो नोक्षणोतिष्कन्दन्ति शर्वारीः मरुतामधामहो दिवि क्षमा च मन्महे मरुत्सु वो दधीमहि स्तोमं यज्ञं च धृष्णुया विश्वे ये मानुषा युगा पान्ति मर्त्यं वृषः अर्हन्तो ये सुदानवो नरो असामिषवसः प्रयज्ञै यज्ञियेभ्यो दिवो अर्चा मरुद्भ्यः आरुक्मैरायुधा नरा ऋष्टीरासृक्षत अन्वेनाङ्गः विद्युतो मरुतो जज्झातीरिव भानुरर्तत्मना दिवः एवा वृधन्त पार्थिवाय उरावन्तरिक्ष वृजने वा नदीनां सधस्थे वा महो दिवः श्रद्धो मारुतमुच्छं सत्यशावसमृद्भासम् उदस्मते शुभे नरः प्रस्पन्द्रायुजतत्मना उदस्मते परुष्ण्यामूर्णा वसत शुन्ध्युवाः उदपव्यारथानामद्रिं भिन्दन्त्योजसा आपाथयो विपाथयोऽन्तस्पथा अनुपथा एतेभिर्मह्यं नामाभिर्यज्ञं विष्टार ओहते अधानरोऽन्यो हते धानियुता ओहते अधा पारावता इति चित्रारूपाणि दर्श्या छन्दस्तुभः कुभन्यव उत्समा कीरिणो नृतुः ते मे केचिन्नतायव ऊमा आसन्दृशिद्विषे यरिष्वारिष्टिविद्युतः कवयः सन्ति वेधसाः तमृषे मारुतङ्गणं नामस्या रमया गिरा अच्छाऋषे मारुतं गणं दानामित्रन्न योषणा दिवो वा धृष्णव ओजसा सुराधिभिरीषण्यत नो मन्वान एषां देवान्। छानवक्षणा दानासा चेतसूरिभिर्यामश्रुतेभिरञ्जिभिः प्रये मे बन्ध्वेषेवां वोचन्त सूरयः पृष्टिं वोचन्त मातरम्। अधा पितरमिष्विनं रुद्रं वोचन्त शिक्वासः। सप्तमे सप्तशाकिन एकामेका शतादादुः। यमुनायामधिश्रुतमुद्राधो गव्यं मृजे निराधो अश्व्यं मृजे। को वेदेति षोडशस्य सूक्तस्य आत्रेयस्यावाश्वो मरुतः। क्रमेण कुबृहत्यनुष्टुपे पुरवुष्णिककुपे सतो बृहति गायत्री सतो बृहति गायत्री सतो बृहति सतो बृहत्यः। को वेद जानामेषां को वा पुरा सुन्नेश्वासमरुतां यद्यो युज्रे कीलास्याः। ऐतान् रथेषु तस्थुषः कशुश्रावकथायायोः। कस्मै सस्रुसुरासे अन्वापय इलाभिर्वृष्टयः सह। ते मा आहुर्याययुर्भद्युभिर्विभिर्मदे नरो मर्या अरेपसा इमान् पश्यन्यतिष्ठुहि। ये अञ्जिषु ये वाशीषु स्वभानवस्रक्षुरुक्ष्णेषु खादिषु श्रायारथेषु धन्वासु। युष्माकं स्मारथाङ्गनो मुदेदधे मरुतो जीरदानवः। वृष्टिद्यावो यतीरीव आयन्नरः सुदानवो ददाशुषे दिवः कोशमचुच्यवुः। विपर्जन्यं सृजन्ति रोदसी अनुधन्वानायन्ति वृष्टयाः। तद्दानाः सिन्धवः क्षोरासारजः प्रससृद्धेनवो यथा। स्यन्नाश्वा इवाध्वानो विमोचने वियद्वर्धन्त वेन्याः। आयातमरुतो दिव आन्तरिक्षादमादुता मावस्थातपरावताः। मावो रसामीतभाकुभाग्रभुर्मावः सिन्धुर्निरीरमत्। मावः परिष्ठात् सरयः पुरीषं यस्मै इत्सुम्नमस्तु वः। तं वश्यर्थं रथानां तेषं गणं मारुतं नव्यासीनाम्। अनुप्रयन्ति वृष्टयाः। शर्धं शर्धं वरेषां व्रातं व्रातं गणं गाणं सुशस्तिभिः। अनुक्रामे मधीतिभिः। कस्मा अद्य सुजाताय रातहव्याय प्रयायुः। एनायामेन मरुताः। येना तोकायतनायाय धान्या अम्बीजं वहध्वे अक्षीतम्। अस्मभ्यं तद्धत्तन यद्वहीमहे राधो विश्वायुसौभागम् अधीयामनिरस्तिरस्वस्तिभिर्हित्वा पद्यमराधीः विष्णीशंयोराप उस्त्रिभेषजं स्याममरुतः सह सुदेवः साहवासति सुवीरो नरो मरुतः समर्त्याः यन्त्रायध्वे स्यामते स्तुहि भोजां स्तुवतो अस्य यामानिरणङ्गाभो नयवासे यतः पूर्वाणि वसखीन्द्रनुह्वय गिरा गृह्णीः कामिनाः प्रशन्धायेति पञ्चदशस्य सूक्तस्य आत्रेष्यावाश्वो मरुतो जगति चतुर्दशी दृष्टुभे प्रशन्धाय मारुताय स्वभानव इमां वाचामनजा पर्वतच्युते घर्मस्तुभे दिवावृष्टयज्वाने द्युम्नश्रावसे मही नृम्णवर्चता प्रवो मरुतस्तविषाऊरन्यवो वयो वृधो अश्वयुजः परिज्रयः संविद्युता दधादिवाशादित्रिदस्वरन्त्यापोवना परिज्रयः विद्युन्मासो नरो अश्मादिद्यवो वादद्विषो मरुतः पर्वतच्युताः अद्वया चिन्मुहुराग्रादुनीवृतस्तनयादमारभसा उरोजसः रुद्राव्यानिशिक्वसो व्या अन्तरिक्षं विरजांसि धूतयः वियज्राजधनावायीयथा विदुर्गाणि मरुतो नाहरिष्यथ तद्वीर्यं वो मरुतो महित्वनं दीर्घं ददान सूर्यो न योजनम् एतानया मे अगृभीतशोचिषो नश्वराण्यन्नयातनागिरिम् अभ्राजिशर्धो मरुतो यदर्न सम्मोषधा वृक्षं कापनेव मेधसः अधस्मानो अरमादिं सजोषसश्चक्षुरिवयन्तमनुनेशधा सुगम् न सजीयते मरुतो न हन्यते न स्रेधति न व्यथते न रिष्यति नास्य राय उपादस्यन्दिनोदय ऋषिं वायं राजानं वासुषूदथा नियुत्वन्तो ग्रामजितो यथा नरो यमनो न मरुतः कबन्धिनाः पिन्वन्त्युत्संयदिनासो अस्वारण्यं दन्ति पृथिवीं मध्वो अन्धसा प्रवत्वादीयं पृथिवी मरुद्भ्यः प्रवत्वादी द्यौर्भावति प्रयद्भ्यः प्रवत्वादीः पथ्या अन्तरिक्ष्या प्रवत्वन्तः पर्वताधीरदानवः यन्मारुतः सभरसस्वर्णरः सूर्य उदीते मदाधादिवो नरः नमोऽश्वाश्वधयन्ताः सिस्रादः सद्यो अस्याध्वानः पारमश्नुधा हंसेषु वरिष्ठयः पत्सुखादयो वक्षस्सु रुक्मा मारुतो रथेषु भाः अग्निभ्राजसो विद्युन्मारुतः। विद्युतो गभस्त्यो क्षिप्रा शीर्षसुविदाता हिरण्यैः तन्नाकामर्यो अगृभीतशोचिषं रुषत्पिप्पालं मरुतो विधूनुथ श्रमस्यन्त वृजनादिद्विषन्त यत्स्वरन्ति घोषं वितातमृतायवाः युष्मादत्तस्य मरुतो विचेतसो रायस्यामरथ्यो वयस्वतः नयो युच्छरिष्यो यथा दिवो ओस्मेरारन्दमरुतः सहस्रिणम् यूयं रयिं मारुतस्पार्हवीरं यूयमृषी भवत सामाविप्रम् यूयमर्वन्दं भरताय वाजं यूयं धत्त राजानं सृष्टिमन्तम् तद्वो यामिद्रवीणं सद्य ऊतयो येन अर्णततनामनुग्रभी इदं सुमे मरुतो हर्यतावचो यस्य तरे मतरसा शतं हिमाः प्रयज्यमे दशरथस्य सूक्तस्य आत्रेयस्यावाश्वो मरुतो अन्त्यात्रिष्टुमे प्रयज्यवो मरुतो भ्राजादृष्टयो बृहद्वयो दधिरे रुक्मवक्षसः ईयन्ते अश्वैः सुयमेभिराशुभिः शुभैः यातामनुरथा अवृत्सत स्वयं दादिध्वेतवीषी यथा विदबृहन्मान्त उर्विया विराजत उदान्तरिक्षं ममिरे व्योजसा शुभैः यातामनुरथा अवृत्सत साकं जाता सुभ्वः साकमुक्षिता श्रिये चिदा प्रतरं वा वृधुर्नराः योगिनः सूर्यस्येव रश्मयः शुभैः यातामनुरथा अवृत्सत आभूषेण्यं वो मरुतो महित्वनं दिदृक्षेण्यं सूर्यस्येव चक्षणम् उतो अस्मामृतत्वे दधातन शुभैः यातामनुरथा अवृत्सत उदीरयथा मरुतः समुद्रतो यूयं वृष्टिं वर्षयथा पुरीषिणः नमो दस्रा उपादस्यन्ति धेनवः शुभैः यातामनुरथा अवृत्सत यदश्वान्दोर्षवृषाधीरयध्वं हिरण्ययान् प्रत्यक्ताङ्गमुग्ध्वम् विश्वायत्स्पृधो मरुतो यस्य दशुभैः यातामनुरथा अवृत्सत न पर्वता न नद्यो वरन्त भो यत्राजिध्वं मरुतो गच्छते दुदत् उदद्या वा पृथिवी यातना परिशुभैः यातामनुरथा अवृत्सत यत्पूर्व्यं मारुतो यच्च नूतनं यदुद्यते वसवो यच्च शस्यते विश्वस्य तस्य भवधानवेदसः शुभैः यातामनुरथा अवृत्सत मृळता नो मरुतो मावाधिष्ठनास्मभ्यं शर्म बहुलं वियन्तन अधिस्तोत्रस्य सख्यस्य दातन शुभैः यातामनुरथा अवृत्सत। यूयमस्मान्नायतमस्यो अच्छानिरंहतिभ्यो मरुतो गृह्णानाः दुषध्वन्नो हव्यदादीयजत्र वयं स्यामपदायोरयीणाम् अग्ने शर्धन्तमिति सूक्तस्य आत्रेयस्यावाश्वो मरुतो बृहती तृतीया सप्तमो सतो बृहत्यौ अग्ने शर्धन्तमागणं पृष्टं रुक्मेभिरञ्जिभिः दिशो अद्य मरुतामवह्वये दिवश्चिद्रोचनादधि यथा चिन्मन्यासे हृदा तदिन्मे जग्मुराशसाः ये तेनेदिष्ठं हवानान्यागमन्तान् वर्धभीमसन्दृशः मेघष्मादेव पृथिवी पराहतामदन्त्येत्यस्मदा वृक्षो नवो मरुतशिमीवाङ्गमो रुद्रो गौरीव भीमयोः नियेरिणन्त्योजसा वृथा गावो न दुर्धरा अश्मानं चित्स्वर्यां पर्वतं गिरिं प्रच्यावयन्ति यामाभिः उत्तिष्ठ नूनमेषां स्तोमैः समुक्षितानाम् मरुतां पुरुतममपूर्व्यङ्गवां सर्गामिव ह्वये युङ्ध्वं ह्यरुषीरथे युङ्ध्वं रथेषु रोहिताः युङ्ध्वं हरी अजिरा धुरिवोढावे वहिष्ठा धुरिवोढावे उदस्य वाज्यारुषस्तु विश्वनीरिहस्माधायि दर्शतः मा भो यामेषु मरुतश्चिरङ्कारत्प्रदं रथेषु चोदया रथन्नु मारुतं वयं श्रावस्युमाहुवामहे आयस्मिन् तस्थौ सुरणानि बिभ्रति स च मरुत्सु रोदसी तं वश्यर्ध्यं रथे शुभं त्वेषं बाणस्युमाहुवे यस्मिन् सुजाता सुभगा महीयते स च मरुत्सु मीढुषी आरुद्रासैत्यसूक्तस्य आत्रेयस्यावाश्वो मरुतो जगति अन्ते द्वेष्टुभौ आरुद्रास इन्द्रावन्तः सजोषासो हिरण्यरथाः सुविताय गन्तना इयं वो अस्मत्प्रतिहर्यते मतिस्तृष्णजेन दिव उत्साहुदन्यवे वाशीमन्तरिष्टिमन्तो मनीषिणः सुधन्वानैषुमन्तो निषङ्गिनाः स्वश्वास्तसुरथा कृष्णिमातरस्वायुधा मारुतो याधनाशुभम् धूनुदद्यान् पर्वतान् दाशुषेव सुनिवो वनान्यहते यामानो भिया कोपयाथ पृथिवीं वृष्णिमातरः शुभे यदुग्रा पृथातीरयुध्वम् वातत्विषो मरुतो वर्षनिर्णिजो यमायि वसुसादृशः सुपेशसः पिशङ्गाश्वारुणाश्वा अरेपसः प्रत्वक्षसो महिनाद्यौरीवोरवाः रुद्रप्साञ्जिमद्रुहो। रयिमन्तः सुदानवस्तेजसन्दृशो अनवभ्रराधसः। सुजातासो जनुषा रुक्मवक्षसो दिवो अर्कामरुतन्नाम भेजिरे। ऋष्टयो वो मरुतो अंसयोरधिसह ओजो बाह्वोर्वो बलं हितम्। ब्रह्मा शीर्षस्वायुधारथेषु वो विश्वामश्रीरधितनूषु बिभिषे। गोमदश्वाभद्रधावत्सुवीरं चन्द्रभद्राधो मरुतो ददानः। प्रशस्तिन्नः कृणुत रुद्रियासो भक्षीयवो वासो दैव्यस्य। हयेन रो मरुतो मृळता नस्तु वीमघासो अमृतारुदज्ञाः। सत्यश्रुतः कवायो युवानो बृहद्गिरयो बृहदुक्षमाणाः। तमो आत्रेयस्यावाश्वो मरुतस्तृष्टुप्। तमो नूनं तवीषीमन्तमेषां स्तुषे गणं मारुतं नव्यासीनाम्। य आश्वश्वा अमावद्वहन्त उतेशीरे अमृतस्य स्वराजाः। त्वेषं गणं तव सङ्खादिहस्तं धुनिव्रतं मायिनं दादीवारम्। मयो भुवो ये अमीता महित्वा वन्दस्व विप्रतु विराधासो नृन्। आवो यन्तो दवाहासो अद्य वृष्टिं ये विश्वे मरुतो जुनन्ति। अयं यो अग्निर्मारुतः समिद्ध एतं जोषध्वं कवयो युवानः। यूयं राजानमिर्यं जनाय बिभ्रदष्टं जायथा यजत्राः। युष्मदेति मुष्टिहा बाहुजूतो युष्मत्सदश्वो मरुतः सुवीराः। अरारिवेदचारमाहेव प्रप्रजायन्ते अकावामहोभिः। कृष्णे पुत्रा उपमासोरभिष्टा स्वया मरुतः सम्मिमिक्षुः। यत्प्रायाजिष्ठपृषादिभिरश्वैर्वीलुपविभिर्मरुतो रथेभिः। क्षोदन्तापो ऋणदेव नान्यभो श्रियो वृषभक्रन्ददुद्यौः। प्रतिष्ठयामन् पृथिवीचीदेशां भर्त्येव गर्भं समिच्छवोधुः। वातान्यश्वान् धुर्यायुज्वर्षं स्वेदं चक्रिरे रुद्रियासः। हयेन रो मरुतो मृळता नस्तु वीमघासो अमृतारुतज्ञाः। सत्यश्रुतः कवायो युवानो बृहद्गिरयो बृहदुक्षमाणाः। प्रवस्वस्य सूक्तस्य आत्रेयस्यावाश्वो मरुतो जगति अन्त्यास्तृष्टुप्। प्रवस्परक्रं सुविदाय धावनेर्चा दिवे पृथिव्या ऋतं भारे। उक्षन्ते अश्वान्तरुषन्तारजोऽनुस्वं भानुं श्राधयन्ते अर्णवैः। अमादेशां भियसा भूमिरेजति नौर्न पूर्णाक्षरदिव्यधिर्यति। दूरे दृशो ये चिदयन्त एमाभिरन्तर्महे विदधे एति नराः। गवामिव श्रियसे शृङ्गामुत्तमं सूर्यो न चक्षुरजासो विसर्जने। अत्यायव सुभ्वा अश्चारावस्थनमर्या इव श्रियसे चेतथा नरः। को महान्ति महतामुदश्नवत्कस्काव्यामरुतः को हपुंस्या। यूयं भूमिं किरणं नरेत प्रयद्भरद्भे सुविताय धावने। अश्वा इवेदारुषासः सबन्धवः शूरा इव प्रयुधः प्रोतयूयुधुः। मर्या इव सुवृधो वावृधुर्नरः सूर्यस्य चक्षुः प्रमीनन्ति वृष्टिभिः। ते ज्येष्ठानिष्ठास उद्भिदो मध्यमासो महासा विवावृधुः। सुजातासो जनुषा पृश्नीमातरो दिवो मर्या नो अच्छा जिगातन। वयो नयेश्रेणी भक्तरोजसान्तान् दिवो बृहतः सानो नस्परि। अश्वास एषामुभये यथा विदुःस्मकुर्वाणस्य नवरो राजुच्यवोः। मिमादृद्यौरदीतिर्वीतये नः सन्धानो चित्रा उषसो यतन्ताम्। आजुक्षुर्दिव्यं कोशमेतर्षे रुद्रस्य मरुतो गृणानाः। सूक्तस्य आत्रेष्यावाश्वो मरुतः सृष्टुभे अन्ते द्वे जगत्यौ। ईडे अग्निं स्वसन्नमोभिर्यः प्रसत्तो विचायत्कृतन्नाः। तथैव प्रभारे वाजयद्भिः प्रदक्षिण्यन्मरुतां स्तोममृद्ध्याम्। आयेतस्तु पृषायेषु श्रुतासु सुखेषु रुद्रा मरुतो रथेषु। वनाचिरुग्राजिहते निवोभिया पृथिवी चित्रे जते पर्वतश्चित्। पर्वतश्चिन्मही वृद्धो विभाय दिवश्चित्सानो रेजतस्वनेवाः। यत्क्रीडाधमरुतरुष्टिमन्त आपायिव सध्यञ्चोधवध्वे। वराजिवेत्रैवसो हिरण्यैरभिस्वदाभिस्तन्वः पिपिश्रे। श्रेयश्रेयांसस्तवसो रथेषु सत्रामहांसि चक्रिरे तनूषु। अज्येष्ठासो अकानिष्ठास एते सम्भ्रातारो वावृधः सौभागाय। युवा पिता स्वपा रुद्रयेषां सुदुघा वृष्णिः सुदिना मरुद्भ्यः। यदुत्तमे मारुतो मध्यमे वा यद्वा वमे सुभगासो दिविष्ठा। अतो नो रुद्रा उत वान्वा अस्याग्ने विद्दाधविषो यद्यजामा। अग्निश्च यन्मारुतो विश्ववेदसो दिवो वहद्ध उत्तरादधिष्णुभिः। ते मन्दसानाधुना योरिषादसो वामन्धत्त यजामानाय सुन्वते। अग्ने मरुद्भिः शुभयद्भिर्ऋक्वाभिः सोमं पिब मन्दसानो गानश्रिभिः। पावकेभिर्विश्वमिन्वेभिरायुभिर्वैश्वानर प्रतिमा केतुना सजूः केष्ठानरयितेकोनविंशतिर्यस्य आत्रेयस्यावाश्वः आद्यानां चतस्ॄणां मरुतः पञ्चम्यादि चतस्ॄणां महती शशीयसी उत्तमे उत्तमे पतिरपस्त्या पुरुमीळ्हः धेनूनामित्यस्य अस्तारः एतं मे स्तोममित्यादितिस्रीणां रथी विनिर्गायत्री पञ्चम्यनुष्टुभे बृहती श्रेष्ठतमाय एका एकायया परमस्या परावताः क्वावोऽश्वा क्वा आभीषवः कथं शेककथायाया पृष्ठे सदो नसोर्यमाः जगणे चोदयेषां विसक्तानि नरो यमो पुत्रकृतेन जनायः परावीरासहेतनमर्या सोभद्रजानयः अग्नितपो यथा साथा सहस्राश्व्यं पशुमुदगव्यं शतावायम् शावाश्वस्तुताय यादोर्वीरायोपबर्बृहत् उदत्वा स्त्रीशशीयसि पुंसो भावति यस्यासि अदेवत्र राधसाः विराजानादिजसोरिं विदृश्यन्तं विकामिनम् देवत्रा कृणुते मनाः उदकाले मो अस्तु तः पुमाङ्गिरि ब्रुवे पणिः स वैरादेय इत्समः उत मे रवद्युपतिर्मा मन्दुषी प्रयिष्यावाय वर्तनिम् विरोहिता पुरुमेधाय ये मधुर्विप्राय दीर्घयाशसे यो मे धेनूनां शतं वैददश्विर्यथा ददात् तरन्त एव मंहना यैं वहन्नाशुभिः पिबन्तो मदिरं मधु अत्र श्रवांसि दधिरे येषां श्रियाधिरोदसी बिभ्राजन्ते रथेष्वा दिवि रुक्मैवोपरि युवासमारुतो गणस्त्वेषरथो अनेद्यः शुभय्या प्रादिष्कुतः ओ वेद नूनमेषां यत्रा मदन्ति धूतायः ऋतजाता अरेपसाः यूयं मर्तं विपन्यवः प्रणेतार इत्थाधिया श्रोतारो यामाहुतिषु तेनो वसो निकाम्या पुरुश्चन्द्रारीषादसः आयज्ञियासो ववृत्तना एवं मे स्तोममूर्म्येताभ्याय परावः यो देवि रथीरीव उत मे वोचतातिथि सुतसो मे रथावीतौ न कामो अपवेति मे एष क्षेति रथावीतिः। वीतिर्मघवा गोमतीरनु पर्वतेष्वपश्रितः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः।